काषायमंशुकमिव प्रकटं दधानो माणिक्यकुण्डलरुचिं ममताविरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावककटाक्षयतीश्वरोऽसौ पाषाण एव हरिनीलमनिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलदमे च किमाततस्ते कामाक्षि शून्यमुपमानमपाङ्गलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचाकृतमन्दहासा श्यामा कटाक्षसुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथमामनन्ति शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च ओष्टप्रभापटलविद्रुममुद्रिते ते भ्रूवल्लीवीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि वारिभरपूरणलम्बमान कालाम्बुवाहसरणिं लभते कटाक्षः मन्दस्मितैर्धवलितामणिकुण्डलांशु सम्पर्कलोहितरुचिस्त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपारसनिर्झराम्भः सम्पर्कपक्ष्मलरुचिस्त्वदपाङ्गमाला गोभिः सदा पुररिपोरभिलक्ष्यमाना दूर्वा कदम्बकविडम्बनमातनोति हृत्पङ्कजं मम विकासयतु प्रमुष्णन् उल्लासमुत्पलरुचेस्तमसां निरोद्धा दोषानुषङ्गजडतां जगतां धुनानः कामाक्षि वीक्षणविलासदिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमः प्ररोहः प्रत्यङ्मुखं तु नयनं स्तिमितं मुनीनां प्राकाश्यमेव नयतीति परं विचित्रम् कामाक्षि वीक्षणरुचायुधि निर्जितं ते नीलोत्पलं निरवशेषगताभिमानम् आगत्य तत्परिसरं श्रवणावतंस व्याजेन नूनमभयार्थनमातनोति आश्चर्यमम्बवदनाभ्युदयावलम्बः कामाक्षि चञ्चलनिरीक्षणविभ्रमस्ते धैर्यं विधूय तनुते हृदि रागबन्धं शम्भोस्तदेव विपरीततया मुनीनां जन्तोः सकृत्प्रणमतो जगदेड्यतां च तेजस्वितां च निशितां च मतिं सभायां कामाक्षिमाक्षिकझरीमिव वैखरीं च लक्ष्मीं च पक्ष्मलयति क्षणवीक्षणं ते कादम्बिनी किमयतेन जलानुषङ्गं भृङ्गावली किमुररीकुरुतेन पद्मं किं वा कलिन्दतनया सहतेन गङ्गां कामाक्षि निश्चयपदं न तवाक्षि लक्ष्मीः काकोलपावकतृणीकरणेऽपि दक्षं कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽप्यनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूररसवर्धितमम्बमोह कन्दोद्गतं भवमयं विषपादपं मे
तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरी कटाक्षकुठारधारा कामाक्षि घोरभवरोगचिकित्सनार्थम् अभ्यर्थ्य देशिककटाक्षभिषक्प्रसादात् तत्रापि देवि लभते सुकृती कदाचित् अत्यन्तदुर्लभमपाङ्गमहौषधं ते कामाक्षि देशिककृपाङ्कुरमाश्रयन्तो नानातपोनियमनाशितपाशबन्धाः वासालयं तव कटाक्षममुं महान्तः लब्ध्वा सुखं समधियो विचरन्ति लोके साकूतसंलपितगर्भितमुग्धहासं व्रीडानुरागसहचारिविलोकनं ते कामाक्षि कामपरिपन्थिनि मारवीर साम्राज्यविभ्रमदशां सफलीकरोति कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रूवल्लिचापकुटिलीकृतिमेव चित्रं स्वाधीनतां तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुखलाभमपाङ्गवीरः कामाङ्कुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसां प्रददाति कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथमेष महामुनीनां कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रं तथापि नितराममुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुं प्रतिमारताप मोहान्धकारजलदागमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलं कबलीकरोतु व्यामिश्रमे च करुचिस्त्वदपाङ्गकेकी कामाक्षि मन्मथरिपोरवलोकनेषु कान्तं पयोजमिव तावकमक्षिपातं प्रेमागमो दिवसवद्विकचीकरोति लज्जाभरो रजनिवत् कुमुलीकरोति मूको विरिञ्चति परं पुरुषः कुरूपः कन्दर्पति त्रिदशराजति किं पचानः कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुचक्षणं ते नीलालकामधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटरूढबिसाङ्कुरन्ति कारुण्यमम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोकनं ते आकाङ्क्ष्यमानफलदानविचक्षणायाः कामाक्षि तावककटाक्षककामधेनोः सम्पर्क एव कथमम्ब विमुक्तपाश बन्धास्फुटं तनुभृतः पशुतां त्यजन्ति संसारघर्मपरितापजुषां नराणां कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दनकर्दमन्ति मुक्ता गुणन्ति हिमवारिनिषेचनन्ति प्रेमाम्बुराशि सततस्नपितानि चित्रं कामाक्षि तावककटाक्षनिरीक्षितानि सन्धुक्षयन्ति मुहुरिन्धनराशिरीत्या मारद्रुहो मनसि मन्मथचित्रभानुं कालाञ्जनप्रतिभटं कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावं काञ्चीविहाररसिके कलुषार्तिचोरं कल्लोलयस्व मयि ते करुणाकटाक्षम्
क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन चूततरुमूलगतस्य पुंसः कान्तेन किञ्चिदवलोकयलोचनस्य प्रान्तेन मां जननि काञ्चीपुरी विभूषे कामाक्षि केऽपि सुजनास्त्वदपाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तंसकल्पितचकोरकुटुम्बपोषाः नक्तं दिवप्रसवभूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्मजलधेः कलशीसुतेन पाशत्रयाद्वयममी परिमोचनीयाः अत्यन्तचञ्चलमकृत्रिममञ्जनं किं झङ्गारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु हुताशनसङ्गहीनः कामाक्षि नेत्ररुचिनीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्ति बीजाय विभ्रममदोदय घूर्णिताय कन्दर्पदर्पपुनरुद्भवसिद्धिताय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरो मकरकेतनविभ्रमाणां निन्दाङ्कुरो विदलितोत्पलचातुरीणां दीपाङ्कुरो भवतमिश्रकदम्बकानां कामाक्षि पालयतु मां त्वदपाङ्गपातः कैवल्यदिव्यमनिरोहणपर्वतेभ्यः कारुण्यनिर्झरपयः कृतमज्जनेभ्यः कामाक्षि किङ्करितशङ्करमानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षणविभ्रमेभ्यः अल्पीय एव नवमुत्पलमम्बहीना मीनस्य वा सरणिरम्बुरुहां च किं वा दूरे मृगी ततसमञ्जसमञ्जनं वा कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभवद्गरलपङ्किलशङ्करोरः सीमाङ्गने किमपि रिङ्खणमादधानः हेलावधूतललितश्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषां नवसूक्तिधाटी चूताटवीषु बुधकोकिललाल्यमानं माध्वीरसं परिमलं च निरर्गलं ते कामाक्षि वीक्षणविलासवसन्तलक्ष्मीः कूलङ्कषं वितनुते करुणाम्बुवर्षी सारस्वतं सुकृतिनः सुलभं प्रवाहं तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गिं कामाक्षि किं तव कटाक्षमहाम्बुवाहः जागर्ति देवि करुणाशुकसुन्दरी ते ताटङ्गरत्नरुचिदाडिमखण्डशोणे कामाक्षि निर्भरकटाक्षमरीचिपुञ्ज माहेन्द्रनीलमणिपञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामति श्रुतिमसौ तव दृष्टिपातः किं च स्फुटं कुटिलतां प्रकटीकरोति भ्रूवल्लरी परिचितस्य फलं किमेतत् येषा तवाक्षि सुषमा विषमायुधस्य नारा च वर्षलहरी नगराजकन्ये शङ्के करोति शतधा हृदि धैर्यमुद्रां श्रीकामकोटियदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमान त्राणेम भक्तमनसां करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि
शोणेन शोषय शिवे मम शोकसिन्धुं मारद्रुहामुकुटसीमनिलाल्यमाने मन्दाकिनी पयसि ते कुटिलं चरिष्णुः कामाक्षि कोपरभसात्वलमानमीन सन्देहमङ्कुरयति क्षणमक्षिपातः कामाक्षि संवलितमौक्तिककुण्डलांशु चञ्चत्सितश्रवणचामरचातुरीकः स्तम्भे निरन्तरमपाङ्गमये भवत्याः बद्धश्च कास्ति मकरध्वजमत्तहस्ती यावत्कटाक्षरजनीसमयागमस्ते कामाक्षि तावदचिरान्नमतां नराणाम् आविर्भवत्यमृतदीधितिबिम्बमम्ब संविन्मयं हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविटपीव भवत्कटाक्षः दित्सुः समस्तविभवं नमतां नराणाम् भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परं विचित्रम् अज्ञातभक्तिरसमप्रसरद्विवेकम् अत्यन्तगर्वमनधीतसमस्तशास्त्रम् अप्राप्तसत्यमसमीपगतं च मुक्तेः कामाक्षि नैव तव काङ्क्षति दृष्टिपातः अत्यन्तशीतलमनद्गलकर्मपाक काकोलहारि सुलभं सुमनोभिरेतत् पीयूषमेव तव वीक्षणमम्ब किं तु कामाक्षि नीलमिदमित्ययमेव भेदः पातेन लोचनरुचेस्तव कामकोटि पोतेन पातकपयोधिभयातुराणाम् भूतेन तेन नवकाञ्चनकुण्डलांशु वीतेन शीतलय भूधरकन्यके माम्